ராதே கிருஷ்ணா. கண்டம் 1 அத்தியாயம் 12. அத द्वादशोऽध्यायः. सौनगोवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशिष्णोरुतेजसा उत्तराया हतो गर्भ ईशेनाजीवितः पुनः तस्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यदैवासि सप्रेत्ये गतवान् यदा तदिदं सोढुमिच्छामो गतितुं यदि मन्यसे ब्रूहि नः श्रद्धदानानां यस्य ज्ञानमदाशुकः श्रुतोवाच अबीपलद्धर्मराजः पितृवद्रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदकृतवो लोका महिषी भ्रातरो मही जम्बूदीपाधिपत्यं च यसच्चत्रिदिवङ्गतं किं ते कामासुरस्पार्हा मुकुन्दमनसो द्विजाः अधिजगृर्मुदविराज्ञः सुतितस्य यदोदरे मा दुर्गर्भगतो वीरः स तदा भृगुनन्दन ददर्श पुरुषं कञ्चित् दक्ष्यमानुस्त्रतेजसाम् अङ्गुष्ठमात्रममलं स्फुरत्स्फुरणमौलिनम् अपीच्य दर्शनं श्यामं तडिद्वाससमच्युतं श्रीमद्दीर्घचतुर्बाहुं सप्तकाञ्चनकुण्डलम् क्षतजाक्षं गतापाणिम् आत्मनः सर्वदोदिशं परिभ्रमन्तम् उल्काभां भ्रामयन्तं गतामुहुः अत्र तेजस्वगतया नीहारम् इव गोपतिः विरमन्तं सन्निकर्षे पर्यैषदक इत्यसौ विदूय तदमीयात्मा भगवान् धर्मकोऽभ्युगः विशदोदसमास्यस्य तत्रैवान्तर्दधे हरिः ततः सर्वगुणोदर्गे प्रानुकूलगृहोदये जज्ञे वंशधरः पाण्डोः भूयः पाण्डुरिवौजसाम् तस्य प्रीतमना राजा विप्रैधौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलं हिरण्यं गां महीं ग्रामान् हस्तियास्वान् नृपतिर्वरान् प्रादात् स्वर्णं च विप्रेभ्यः प्रजातीर्थे सतीर्थमिदे तमोच्युर्ब्राह्मणास्तुष्टां राजानं प्रश्रयान्विदम् एष ह्यस्मिन् प्रजातन्धौ पुरूणां पौरवर्षभ दैवेनाप्रतिघातेन शुक्ले संतामुपेयुषे राधो वोनुग्रहार्ताय विष्णुना प्रभुविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहत्सवाः भविष्यति न सन्देहो महाभागवतो महान् युधिष्ठिरोवाच अभ्येषवंस्यान् राजऋषीन् पुण्यश्लोकान् महात्मनः अनुवर्तिता सिद्ध्यससा साधुवादेन सत्तमाः ब्राह्मणावोचुः पार्थप्रजापिता साक्षात् विश्वाकुरिव मानवः ब्रह्मण्यसत्यसन्तश्च दामोदासरतिर्यदाम् एषदाता शरण्यच्च यदा शौसीनरस्थिभिः यशो विदनिता स्वानां दौष्यन्दिरिव यज्वनां धन्विनामग्रनैरेष तुल्यच्चार्जुनयोर्द्वयोः उदास इव दुर्दर्शः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव दिदिक्षुर्वसुदेवोऽसौ स विष्णुः पितरामिव पितामहः समः साम्ये प्रसादे गिरिशोपमः आश्रयः सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णं मनोवृतः दन्दिदेव इवोदारो ययादिरिव धार्मिकः धृत्या बलिसमकृष्णे प्रह्लाद इव सद्गृहः आहर्तैष अश्वमेधानां वृद्धानां पर्युपासकः राजऋषीणां जनयितां शास्ता च उत्पदगामिनां निगृहीता कलेरेश भुवो धर्मस्य कारणात् रक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपत्स्यत उपसृज्य मुक्तसङ्गः पदं हरेः जिज्ञासिदात्मयादात्म्यो मुनिर्व्याससुधादसो यद्वेदं नृपगङ्गायां यास्यद्यद्दागुदोभयम् इति राज्ञ उपादिश्य विप्राजातककोविदाः लब्धापचितयः सर्वे प्रतिजग्मो स्वगान् गृहान् स एष लोके विख्यातः परीक्षित् इति यत्प्रभुः गर्भे दृष्टम् अनुध्यायन् परीक्षेत नरेष्विह स राजपुत्रो ववृदे आशु शुक्लैवोडुभः आपूर्यमाणपितृभिः काष्ठाभिरिव सोन्वहम् यक्ष्यमाणोऽस्वमेतेन ज्ञातिद्रोहजिगासया राजा लब्धधनो दध्यौ अन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोच्युतचोदिताः धनं प्रहीणमाजह्रुः उदीच्यां दिशि बोधिशक
तेन सम्भृतसंभारो धर्मपुत्रो युधिष्ठिरः वादिमेधैर्त्रिभिर्भीतो यज्ञे समयजत् हरिम् आहूतो भगवान् राज्ञा यादयित्वा द्विजैर्नृपम् वासगतिचिन्मासान् सुहृदां प्रियकाम्यया ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः यौ द्वारवतीं ब्रह्मन् सार्जुनो यदि विवृतः श्रीहरये नमः।